शत्रुविनाशनम् अस्मभीष्टप्रदातारं शास्त्रं प्रणमाम्यहं केरलेकेन विग्रहं मार्तत्राणपरं देवं शास्त्रं प्रणमाम्यहं स्वामिये पञ्चरत्नाख्यमेतद्यो नित्यं शुद्धपठेन्नरः तस्य प्रसन्नो भगवान् शास्ता वसति मानसे स्वामिये श्रीभूतनाथ सदा श्रीभूतनाथ सदानंद सर्वभूत दयापर रक्ष रक्ष महाबाहो शास्त्रे तुभ्यं नमो नमः स्वामी श्रीभूतनाथ सदानंद सर्वभूत दयापर रक्ष रक्ष महाबाहो शास्त्रे तुभ्यं नमो नमः स्वामी यानि कानि च पापोहं पापकर्माहं पापात्मं पापसंभवा त्राहिमां कृपया देवा शरणागतवत्सल अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष शिवरीश्वर धर्मशास्त्रदेवताभ्याय नमः इति मंत्रपुष्पनमस्काराणि समर्पयामि पुनः पूजां च करिष्ये धर्मशास्त्रदेवताभ्याय नमः इति छत्रमाच्छादयामि चामरं वीजयामि नित्यं दर्शयामि गीतं श्रावयामि आंदोलिकम् आरोहयामि समस्त राजोपचार शक्तोपचार भक्तोपचार पूजयां समर्पयामि ओम यस्य स्मृत्याचन मोक्षधवा पूजक्रियादीष्णूनं संपूर्णतां यातु सत्त्वबन्धमच्युतं చెప్పండి మంత్రహీనం క్రియాహీనం భక్తిహీనం శబరీశ్వర యత్ పూజితం మయా దేవ పరిపూర్ణం తదస్తు మే అనేన యావశక్తి ధ్యాన ఆవాహనాది షోడశ ఉపచార పూజ